सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां वन्दे गुरुपरम्पराम्। अयि सम्मान्याः सुधीयाः, अहं भोला झा प्राचार्यपदात् लब्धावकाशः श्री भगवानदास आदर्श संस्कृत महाविद्यालयात् हरिद्वारस्थात् श्री गुरुचरणेषु उपविश्य येषां कृपालुचरणानाम् आशीर्भिः यत्किंचित् व्याकरणशास्त्रे किमपि अधीतं तत् आजीवनम् अन्तेवासिभ्यः गुरुदक्षिणारूपेण समर्पितम्। इदानीं लब्धावकाशेपि मयि केचन छात्राः जिज्ञासवः माम् उपयान्ति व्याकरणविषये किमपि अध्येतुं। तान् अध्यापयतो मम मनसि विचारोऽयं समागतः यदि अध्यापनक्रमम् इमं व्हाट्सएप माध्यमेन अथवा यूट्यूब माध्यमेन प्रचार्येत तर्हि देशस्य येषु तेषु भागेषु स्थिताः विपठिषवः अपि किञ्चित् साहाय्यं प्राप्तुम् अर्हन्ति। तेषाम् अपि कश्चन लाभः सम्भवेत् इति धिया अद्य प्रभृति प्रचलितस्य पाठस्य वैयाकरणसिद्धान्तकौमुद्याः उत्तरार्धभागस्य तिङन्तप्रकरणम् आरभ्य पाठः अद्य प्रारभ्यते। जानन्ति भवन्तः शिष्टाचार प्राप्त परंपरायाम् आचार्याः शास्त्रकाराः ग्रंथारंभे संभावित विघ्न विनाश कामनया मंगलम आचरन्ति। शिष्य शिक्षार्थं च तन्मंगलम ग्रंथारंभे निबध्नन्ति। अत्र विषये भगवतो भाष्यकारस्य
अतिमहत्वपूर्णं वचनमस्ति। मंगलादीनि मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते वीरपुरुषकाणि च भवन्ति आयुष्मत्पुरुषकाणि च अध्येतारश्च मंगलयुक्ता यथा स्युः इति भाष्यकारं वचनम् अनुसृत्यैव तत्र भवता श्रीमद्भट्टोजी दीक्षितेन स्वरचितायाः वैयाकरणसिद्धान्तकौमुद्याः प्रारम्भे अपि मङ्गलाचरणं कृतं, मध्ये उत्तरार्धभागस्य आरम्भे अपि मङ्गलाचरणं कृतं, तथा ग्रन्थस्य परिसमाप्तौ अपि आचार्येण मङ्गलाचरणं कृतं, ग्रन्थे निबद्धं च। सर्वेपि जानन्ति कौमुद्याः आरम्भे यद् मङ्गलाचरणम् अस्ति, मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। तथैव आचार्येण मध्ये मङ्गलमाचरितं। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरा। एवमेव ग्रन्थान्ते अपि मङ्गलाचरणं लिखितं। भट्टोजी दीक्षित कृतिः सैषा सिद्धान्तकौमुदी प्रीत्यै भूयाद् भगवतोर्भवानी विश्वनाथै। एतेन त्रिषु स्थानेषु कृतेन मङ्गलाचरणेन किं जातं? भवन्तो जानन्ति यद् व्याकरणाध्ययनक्षेत्रे यावान् प्रचारः अस्याः सिद्धान्तकौमुद्याः अजायत वर्तते च, तावान् समधिकः प्रचारः अन्यस्य कस्यापि ग्रन्थस्य नास्ति। सिद्धान्तकौमुदी विषये अधिकं किं वक्तव्यम्? एतत् पद्यम् एव अस्य सर्वम् अपि महत्त्वं प्रकटीकरोति। कौमुदी यदि जायाति वृथा भाष्ये परिश्रमः, कौमुदी यदि नायाति वृथा भाष्ये परिश्रमः। कौमुदी ज्ञानं विना कोऽपि शिक्षार्थी जिज्ञासुः महाभाष्यस्य गूढ़ं तत्त्वं ज्ञातुं नैव प्रभविष्यति। अतः कौमुद्यध्ययनेन विना महाभाष्याध्ययने प्रवृत्तिर्वृथा भवति। तथैव यदि कौमुदी सम्यक्तया गुरुचरणेषु उपविश्य अधीयते चेत् यावन्तोपि महाभाष्य प्रतिपादिताः एते प्रधानतया विषयाः सन्ति, ते सर्वेपि विषयाः सिद्धान्तकौमुद्यध्ययनेन ज्ञातुं शक्यन्ते। अतः सिद्धान्तकौमुदीम् अधीत्य जनाः व्याकरणशास्त्रे प्रौढाः विद्वांसो भवितुम् अर्हन्ति इत्यस्मिन् विषये नास्ति कस्यापि मनसि संशीतिलेशो। अतएव सम्पूर्णे भारते भारतात् बहिरपि अस्य ग्रन्थस्य व्याकरणक्षेत्रे
व्याकरणाध्ययनाध्यापन विषये महान् प्रचारो वर्तते इति सर्वेपि भवन्तः जानन्ति। अस्तु, अधिकम् अनुक्त्वा ग्रन्थारम्भं कुर्मः। सर्वप्रथमं तिङन्तप्रकरणस्य आरम्भे यन्मङ्गलाचरणं ग्रथितम् अस्ति तस्य श्लोकस्य अर्थो अस्माभिः ज्ञातव्यः। श्लोकः अस्ति श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। अस्य श्लोकस्य अन्वयस्तु नितान्तं सुगमः। यादृशः श्लोकः तादृशः एव अन्वयः। पदानां व्यत्यासो न कर्तव्यो भवति। श्रौत्रार्हन्ति चणैः इति तृतीया बहुवचनान्तं पदं, गुण्यैः इत्यपि तृतीया बहुवचनान्तं पदं, महर्षिभिः इत्यपि तृतीया बहुवचनान्तं पदम्। एतानि त्रीणि पदानि तृतीया बहुवचनान्तानि सन्ति। तत्र महर्षिभिः इति पदं विशेष्यं प्रथमे द्वे पदे तस्य विशेषणे स्तः। अग्रे अहर्दिवम् इति अव्ययं वर्तते। तदग्रे तोष्टूयमानः इति शानजन्त प्रकृतिकं सुबन्तं प्रथमैकवचनान्तं पदम्। तदनन्तरं विभुः इत्यपि प्रथमैकवचनान्तं पदम्। विभुः इति विशेष्यपदं श्रौत्रार्हन्ति चणैः गुण्यैः महर्षिभिः अहर्दिवं तोष्टूयमानः इति वाक्यं विभुः इति पदस्य विशेषणम्। मध्ये अपि इति अव्ययं पदम्, अन्ते क्रियावाचकं विजयते तराम् इति अव्ययसमूहः इत्यपि वक्तुं शक्यते। वि इत्यपि अव्ययं, विजयते तराम् इत्यपि अव्ययं वर्तते। इदानीं पदानाम् अर्थो वक्तव्यः। प्रथमं श्रौत्रार्हन्ति चणैः इत्यस्य पदस्य अर्थो विधेयः। तत्र विग्रहः कर्तव्यः। श्रौत्रं च आर्हन्ति च इति श्रौत्रार्हन्त्यौ द्वन्द्वसमासः। ताभ्यां श्रौत्रार्हन्तिभ्यां वित्ताः श्रौत्रार्हन्ति चणाः तैः श्रौत्रार्हन्ति चणाः। इदानीं जिज्ञासा भवितुम् अर्हति, जिज्ञासा कर्तव्यापि। श्रौत्रम् इत्यस्य शब्दस्य कः अर्थः? आर्हन्ति इत्यस्य शब्दस्य कः अर्थः? तत्र शब्दस्य व्युत्पत्तिं विधाय अर्थः अन्वेषणीयः। श्रौत्रम् इत्यस्य विग्रहः श्रोत्रियस्य भावः श्रौत्रम्। तत्र पुनः
शंका भवितुम अर्हति श्रोत्रियः कः, श्रोत्रिय पदस्य कः अर्थः। तत्र प्रथमं श्रोत्रिय पदस्य निर्वचनं कर्तव्यम्। पाणिनीयं सूत्रं वर्तते श्रोत्रियंच्छन्दोधीते। अनेन सूत्रेण श्रोत्रिय शब्दः निपात्यते। कथं? छन्दः अधीते इत्यस्मिन् अर्थे द्वितीयान्तात् वेदपर्यायात् छन्दस् शब्दात् अधीते इत्यर्थे घन प्रत्ययो विधीयते। छन्दस् शब्दात् घनि प्रत्यये अनुबंधलोपे छन्दस् घ इति स्थिते घस्य स्थाने यादेशे भवन्तः सर्वे जानन्ति एव। आयनेयि नीय फ ढ ख छ घाम प्रत्ययादीनाम् इति सूत्रेण प्रत्ययादेः घकारस्य स्थाने यादेशो भवति। एवं प्रकारेण छन्दस् इय इति स्थिते अनेन पूर्वोक्तेन सूत्रेण छन्दस् शब्दस्य स्थाने श्रोत्रादेशो निपात्यते। तथा सति श्रोत्र इय इति रूपे संजाते श्रोत्र शब्दान्त्यस्य अकारस्य यस्येति च इति लोपे वर्ण सम्मेलने श्रोत्रियः सौ प्रथमैकवचने श्रोत्रियः इति रूपं सम्पद्यते। अतः अस्य पदस्य अर्थो भवति छन्दसां वेदानाम् अध्येता, वेदाध्येता, वेदाध्ययनकर्ता, वेदार्थज्ञाता, वेदार्थ तत्ववित् इत्यर्थः श्रोत्रियः। महर्षीणां विशेषणं महर्षयो भवन्ति कीदृशाः श्रोत्रियाः वेदार्थ तत्वविदो भवन्ति, वेदज्ञाः भवन्ति। अत्र द्वन्द्व समास घटितः द्वितीयः शब्दो वर्तते आर्हन्ति। अस्यापि पदस्य निर्वचनं कर्तव्यं, विग्रहपूर्वकम् अर्थो वक्तव्यः। आर्हन्ति इत्यस्य अर्थः अर्हतो भावः, आर्हन्ति। तत्र प्रथमं अर्हन् इति शब्दस्य विवेचनं कर्तव्यम्। अर्हन् इत्यस्य कः अर्थः, यस्य भावः आर्हन्ति। तत्र स्मर्तव्यं यत् अर्हधातुः वर्तते। तस्मात् अर्हधातोः अर्हः प्रशंसायाम् इति सूत्रेण प्रशस्यमाने अर्थे क्षत्रि प्रत्ययो भवति। अनुबंधलोपे अर्हत् वर्ण सम्मेलने अर्हत् इति प्रातिपदिकं जायते। तस्मात् कृदन्तात् अर्हत् इति प्रातिपदिकात् पुल्लिङ्गे प्रथमैकवचने सौ अर्हन् इति रूपं साध्यते। तस्य षष्ठ्यैकवचने अर्हतः इति रूपं। तस्य अर्हतो भावः अर्हन्। षत्वि प्रत्ययान्तस्य अर्हत् शब्दस्य कः अर्थः संजातः? अर्हति इति अर्हन् कुत्र अर्हति? प्रशस्यमानेषु वेद विहित कर्मसु, वेद विहित कर्मानुष्ठाने यः अर्हति, योग्यो भवति, अधिकारी भवति, स भवति अर्हन्। अर्हन् अर्थात वेद विहित कर्मानुष्ठानाधिकारी, वेद विहित कर्मानुष्ठान योग्यतावान।
महर्षयो भवन्ति। वेदविहितानां तेषां श्रौतानां कर्मणाम् अनुष्ठाने अधिकारिणो भवन्ति के महर्षयः। तस्य अर्हतो भावः आर्हन्ति। यथा श्रोत्रियस्य भावः श्रौत्रं तथा अर्हतो भावः आर्हन्ति। अर्हत शब्दात् श्यय प्रत्ययो भवति। गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रस्थेन अर्हतो नुं च इति वार्तिकेन श्यय प्रत्ययो भवति, प्रकृतेः नुमागमश्च भवति। अर्हत शब्दात् श्यय प्रत्यये अनुबंध लोपे प्रकृतेर्नुमागमे श्ययः हित्वात् प्रकृतेः आदिवृद्धौ आर्हन्त्य इति प्रातिपदिकं जायते। अस्य प्रयोगः नपुंसकलिङ्गेऽपि भवति। आर्हन्त्य शब्दस्य प्रयोगः नपुंसकलिङ्गेऽपि भवति। आर्हन्त्यम् अयमपि प्रयोगोऽस्ति। किञ्च लोकात् अस्य शब्दस्य प्रयोगः स्त्रीलिङ्गेऽपि भवति। स्त्रीलिङ्गप्रयोगे स्त्रीत्वविवक्षायां श्यय प्रत्ययान्तात् आर्हन्त्य शब्दात् षित्वात् षित् गौरादिभ्यश्च इति नीष् प्रत्ययो भवति। अनुबन्धलोपे नीषि ईकारः अवशिष्यते। आर्हन्त्य ई इति स्थिते आर्हन्त्य शब्दावयवस्य तद्धित प्रत्ययावयवस्य यकारस्य हलस्तद्धितस्य इति लोपो भवति। अकारस्य च यस्येति च इति लोपो भवति। ततः आर्हन्त इति प्रकृतौ अवशिष्यते। निशः ईकारेण सह संयोगे आर्हन्ति इति जायते। तस्मात् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया ण्यन्तात् प्रथमैकवचने सौ आर्हन्ति इति रूपम्। एवं च इमे द्वे पदे सूत्रनिर्देशपुरस्सरम् अस्माभिः संसाधिते। अर्थश्च संजातः श्रौत्रम् अर्थात वेदाध्ययन कर्तृत्वम्, आर्हन्ति अर्थात वेद विहित कर्मानुष्ठान योग्यत्वम्। श्रौत्रं च आर्हन्ति च श्रौत्रार्हन्त्यो द्वन्द्वसमासः अस्ति। तस्मात् श्रौत्रार्हन्ति शब्दात् तेन वित्तश्चुञ्चुप् चणपौ इति सूत्रेण श्रौत्रार्हन्तिभ्यां वित्ताः इत्यस्मिन् अर्थे चणप प्रत्ययो भवति। अकारस्य संज्ञायां लोपे चण इति प्रत्यये अवशिष्यते। तथा च श्रौत्रार्हन्ति चण इति प्रातिपदिकं तद्धितान्तं संजायते। तस्मात् प्रथमा बहुवचने जषि श्रौत्रार्हन्ति चणाः, तृतीया बहुवचने च धिसि श्रौत्रार्हन्ति चणैः इति समस्तम् एकं पदं निष्पन्नं संसिद्धम्। अर्थश्च भवद्भिः ज्ञातः स्यात् इति मन्ये। श्रौत्रार्हन्ति चणैः इति पदस्य अर्थः सम्यक्तया ज्ञातः। यदि न ज्ञातश्चेत्, यदि कापि शंका स्यात्, कोऽपि सन्देहः स्यात्, कोऽपि विषयः अस्पष्टः स्यात्, तर्हि भवद्भिः
प्रष्टुं शक्यते। पुनः स्पष्टं कर्तुं प्रयतिष्यामहे। अर्थः अवगतः स्पष्टतया? अग्रे सरामः। द्वितीयं विशेषणपदं वर्तते गुण्यैः। लघुसिद्धान्तकौमुद्याम् अपि गुण्यशब्दस्य प्रयोगः ततो वर्तते। लघुसिद्धान्तकौमुद्याः प्रारम्भे मङ्गलाचरणे शुद्धां गुण्याम् अत्रापि गुण्यशब्दस्य प्रयोगः अस्ति। गुण्यैः। गुण्यैः इत्यस्य अर्थः प्रशस्तगुणवद्भिः। कथं? गुणाः प्रशस्ताः गुणाः सन्ति येषां ते गुण्याः। मत्वर्थीय प्रकरणे रूपादाहत प्रशंसयोर्यप् इति सूत्रेण रूप शब्दात् यप् प्रत्ययो विहितः। रूप्यः कारशापणः रूप्यो गौः इति प्रयोगाः दर्शिताः। तत्रैव सूत्रे वार्तिकम् अस्ति अन्येभ्योऽपि दृश्यते। यथा रूप शब्दात् प्रशंसायाम् अर्थे यप् प्रत्ययो भवति रूप्यो गौः, तथैव प्रशंसायाम् अर्थे अन्येभ्योऽपि केभ्यश्चित् शब्देभ्यः यप् प्रत्ययो भवति। तत्र महाभाष्ये उदाहृतं गुण्याः ब्राह्मणाः। गुणशब्दात् यपि प्रत्यये गुण्यशब्दः सिद्ध्यति। ब्राह्मणानां विशेषणं प्रदत्तं। ब्राह्मणाः गुण्याः, गुण्याः ब्राह्मणाः उदाहृतं वर्तते महाभाष्ये। तथैव अत्रापि महर्षिभिः इत्यस्य पदस्य विशेषणं वर्तते गुण्यैः। गुण्यैः इत्यस्य अर्थः सञ्जातः प्रशस्तगुणवद्भिः। गुणाः प्रशस्ताः सन्ति येषां ते गुण्याः। गुणशब्दात् रूपादाहत प्रशंसयोर्यप् इति सूत्रस्थेन अन्येभ्योऽपि दृश्यते इति वार्तिकेन यपि प्रत्यये अनुबन्धलोपे गुणशब्दात् कारस्य अन्त्यस्य यस्येति च इति लोपे वर्णसम्मेलने गुण्य इति प्रातिपदिकं जायते। तस्मात् तृतीया बहुवचने भेसि गुण्यैः इति रूपं सञ्जातं। तर्हि गुण्यैः इत्यस्य अर्थः प्रशस्त गुणवन्तः ये महर्षयः, तैः गुण्यैः महर्षिः। महर्षिणां प्रशस्ताः गुणाः भवन्ति। तत्र केचित् गुणास्तु पूर्वविशेषणे वर्णिताः एव सन्ति। वेदाध्ययनकर्तृत्वं, वेदार्थतत्त्वज्ञातृत्वं, वेदविहित कर्मानुष्ठान संलग्नत्वं। महर्षयः वेदान् अधीयते, वेदान् अध्यापयन्ति, वेदार्थतत्त्वं जानन्ति, वेदार्थतत्त्वं बोधयन्ति। वेदविहित कर्माणि निरन्तरं विदधति। तपः पूर्वकं तेषां जीवनं भवति। तपो विद्या च विप्रस्य इति मनुना यदुक्तं तदनुसारं तपस्विनः विद्यावन्तश्च ते महर्षयो भवन्ति। तेषां गुणाः सन्ति। किञ्च तपः स्वाध्याय संयमादिभिः सहैव तेषां गुणाः भवन्ति।
वेदांत शास्त्र विचारणाय यथा वेदांत सारे उक्तानि साधनानि साधन चतुष्टय संपन्न प्रमाता अधिकारी भवति कानि तानि साधनानि इति तत्र उक्तम् साधनानि तु नित्यानित्यवस्तु विवेकः इहामुत्रार्थ फल भोग विरागः समाधि षट्क संपत्ति मुमुक्षुत्वानि एतानि साधनानि सन्ति तैः प्रशस्तैः साधनैः सम्पन्नाः महर्षयो भवन्ति महर्षयः अत्रापि समासो वर्तते महान्तश्च ते ऋषयश्च महर्षयः यथा महान्तश्च ते वैयाकरणाश्च महावैयाकरणाः तथा महान्तश्च ते ऋषयश्च महर्षयः ऋषयो मंत्रद्रष्टारः इति प्रसिद्धमेव मंत्रद्रष्टारो ऋषयो भवन्ति अत्र महत्शब्दस्य ऋषिशब्देन सह केन सूत्रेण समासः भवितुम् अर्हति इति भवद्भिः यदि वक्तुं शक्यते तर्हि वक्तव्यम् सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः महत्शब्दस्य यथा षट्शब्दस्य तथैव महत्शब्दस्य परमादीनशब्दानां च पूज्यमानैः प्रशस्यमानैः प्रशस्यमान अर्थवाचकैः प्रशस्यमानार्थवाचकैः शब्दैः सह समासो भवति स च कर्मधारयो भवति महान्तश्च ते ऋषयः महर्षयः तैः महर्षिभिः अत्र कर्मधारे समासो अग्रे पदमस्ति अहर्दिवम् अहनि च दिवा च इति अहर्दिवम् अहनि अर्थात दिने दिवा अर्थात दिने विप्सावत यद्यपि उभयोः पदयोः अर्थः एक एव एकस्मिन् अर्थे साहित्यं भवितुं नार्हति तथापि व्यक्तिभेदम् आदाय अहन् शब्दवाच्यः दिवस व्यक्तिः वाच्या अहन् शब्दवाच्या दिवस व्यक्तिः एका भिन्ना दिवा शब्दवाच्या दिवस व्यक्तिः भिन्ना इति व्यक्तिभेदम् आदाय साहित्यं स्वीकृत्य द्वन्द्वः प्राप्तुम् अर्हति किन्तु तं प्राप्तम् अपि द्वन्द्वं बाधित्वा अत्र एकशेषः प्राप्यते केन एकशेषः केन प्राप्यते यदि वक्तुम् अर्हति भवान् तर्हि उच्यतां विरूपाणामपि समानार्थानाम् इत्यनेन वार्तिकेन एकशेषः प्राप्यते अर्थस्तु एकः समानः वर्तते द्वयोः पदयोः परन्तु शब्दे वैरूप्यं वर्तते यथा घटश्च कलशश्च इति घटौ किंवा कलशौ इति एकशेषो भवति तथैव अत्रापि शब्दवैरूप्याभावात् अर्थसारूप्येपि शब्दवैरूप्याभावात् एकशेषः प्राप्यते तमपि एकशेषं बाधित्वा अत्र द्वन्द्वः तितो वर्तते केन
अचतुर विचतुर सुचतुर स्त्री पुंस्वधेमन दुहत् साम वाङ्मन साक्षी ध्रुवदार गौर्वष्टिव पदष्टिव नक्तन्तिव रात्रिन्तिव हरदिव सरदसा निश्रेयस पुरुषायुषद्वायुषत्र्यायुषद्यजुष जातोक्ष महोक्ष वृद्धोक्ष पशुनगोष्ठ स्वाहा वृद्धोक्ष पशुनगोष्ठ स्वाहा संतोक्ष महोक्ष वृद्धोक्षो पशुनगोष्ठ स्वाहा वृद्धोक्षो पशुनगोष्ठ स्वाहा स्वाहा नास्ति स्वाहा अचतुर विचतुर सुचतुर स्त्री पुंसा धेन्वन दुहर्क साम वाङ्मन साक्षी भ्रुव वाङ्मन साक्षी भ्रुव दारगवोर्वष्ठीव पदष्ठीव नक्तन्दिव रात्रिन्दिव हरदिव सरजस निःश्रेयस पुरुषायुष द्व्यायुष त्रयायुष यजुष त्रयायुष ऋग यजुष नंदौ कृते त्रयायुष यजुष जातोक्ष महोक्ष वृद्धोक्षो पशून गोष्ठ स्वाहा इति सूत्रं वर्तते। अस्मिन् सूत्रे पंचविंशतिः पदानि सन्ति शब्दाः सन्ति ये अच् प्रत्ययान्ताः समासान्तः अच् प्रत्ययो भवति अच् प्रत्ययान्ताः निपात्यन्ते। अच् प्रत्ययस्तु सर्वत्र भवत्येव यत्र कुत्रचित् अन्यत् अपि निपातनम् अस्ति। अहर्दिवम् अत्र पदे अहर्दिव शब्दस्य उल्लेखो वर्तते सूत्रे नक्तन्दिव रात्रिन्दिव हर्दिव नक्तन्दिवं साध्यते रात्रिन्दिवं साध्यते एवं अहर्दिवम् इत्यपि साध्यते। अहनि च दिवा च इत्यर्थे एकशेषं बाधित्वा अनेन अचतुर विचतुर इत्यादिना सूत्रेण द्वन्द्वसमासः अपि विधीयते। अन्यथा तु एकशेषः स्यात् एकस्य पदस्य लोपः स्यात् एकः एव पद एकमेव पदम् अवशिष्येत। किन्तु अनेन सूत्रेण एकशेषं बाधित्वा द्वन्द्वसमासः कृतः। द्वन्द्वे कृते शुभ लुकि अहनि इत्यत्र सप्तमी वर्तते तस्य लुकि अहन् दिवा इति रूपे संजाते समासान्तः अच् प्रत्ययो भवति। अहन् दिवा अचि परे दिवा शब्दाकारस्य यस्यति च इति लोपो भवति। अहन् शब्दस्य नकारस्य रोसुपि इति रेफादेशो भवति। यद्यपि समासे कृते सुपः लुक् अस्ति तथापि प्रत्ययलक्षणेन सुप् परः स्यात् अतः रेफादेशः कथं भविष्यति इति शङ्का न कर्तुं शक्यते। कथं न कर्तुं शक्यते यतोहि लुकालुप्ते प्रत्ययलक्षणं न भवति। लुक् शब्देन लोपो वर्तते केन सूत्रेण सुपः लुक् केन सूत्रेण वर्तते सुपो धातु प्रातिपदिकोः इति सूत्रेण समासस्य प्रातिपदिकसंज्ञायां प्रातिपदिकावयवस्य सुपो लुक् भवति। सुपो लुकि कृते प्रत्ययलोपे प्रत्ययलक्षणम् इति प्राप्तस्य प्रत्ययलक्षणस्य निषेधो भवति। लुकालुप्ते प्रत्ययलक्षणं नैव भवति। अतः प्रत्ययलक्षणाभावात् सुपरत्वं नास्ति। तस्मात् रो सुप् इति सूत्रं निर्बाधं प्रवर्तते। नकारस्य रेफादेशो भवति। अतएव तस्य उत्वादिशङ्का नास्ति। रेफादेशे कृते अहर् दिव इति रूपं जातं। सौ नपुंसकलिङ्गे
अहर्दिवम् सुप् अव्ययात् सुप् लुकं बाधित्वा नाव्ययी भावादतुं तु पंचम्याः इति सुखः अमादेशो भवति। अहर्दिवम् इति रूपं शाक्यते। अहर्दिवम् अर्थात् अहनि अहनि प्रतिदिनं। अहर्दिवं प्रतिदिनम् एकस्मिन्नेव दिने न अपितु दिनं दिनं प्रतिदिनम् अहरहः महर्षिभिः किं क्रियते? महर्षिभिः अहरहः किं क्रियते? तत्र उच्यते तोष्टुयमानः कः? विभुः। विभुः अर्थात् सर्वव्यापकः परमात्मा परब्रह्म। अहरहः भृशं निरन्तरं पौनः पुण्येन स्तूयते। परमात्मा महर्षिभिः प्रतिदिनं पुनः पुनः भृशं स्तूयते। तोष्टुयमानः स्तु धातोः ष्टुञ् स्थितौ ष्टुञ् स्तुतौ शोपदेशः धातुः वर्तते। धात्वादेः सहसः इति मूर्धन्यस्य षकारस्य दन्त्यादेशे मूर्धन्यषकार सकाराभावे ष्टुत्वस्य निवृत्तौ धातुः सम्पद्यते स्तु स्तु धातुः। तस्मात् स्तु धातोः यङ् प्रत्ययो भवति। धातोरेकाचो हलादेः क्रियासमभिहारे यङ् क्रियासमभिहारे अर्थे ओनः पुण्यं भृशार्थश्च क्रियासमभिहारः तस्मिन् समभिहारे अर्थे यङ् प्रत्ययो भवति। यङि प्रत्यये कृते किं रूपं जातं? स्तु य। यङि प्रत्यये स्तु धातुः उकारस्य दीर्घो भवति। केन? अकृत् सार्वधातुकयोः अकृत् सार्वधातुकयोः दीर्घः इति सूत्रेण। उकारस्य दीर्घे कृते किं रूपं जातं? स्तूय। स्तूय इति यङन्तो धातुः धातुसंज्ञा भवति स्तूय इत्यस्य। केन सूत्रेण? सनाद्यन्ता धातवः। सनाद्यन्ता धातवः। सनादिषु यङ् अपि अस्ति। सनादयः स्मर्यन्ते न भवद्भिः? के सन्ति सनादयः? सन् क्यच् काम्यच् यं क्यशो था चार क्विब णिच् यङौ तथा यगाय इयं इयं णिं चेति द्वादशानि सनादयः। द्वादशसु सनादिषु अंतर्भवति यङ्। अतः यङन्तस्य स्तूय इत्यस्य सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञा भवति। संयङोः इति सूत्रेण यङन्तस्य धातोर्द्वित्वं भवति। धातोः प्रथमस्य एका च स्तु इत्यस्य द्वित्वं भवति। द्वित्वे कृते स्तु स्तूय इति रूपं जायते। पूर्वस्य अभ्याससंज्ञायां हलादिः शेषः इत्यनेन प्राप्तं हलादिशेषं बाधित्वा शरपूर्वाः खयः इति सूत्रेण शरपूर्वकत्वात् खयः तकारस्य शेषः सकारस्य लोपो भवति। आदेः सकारस्य लोपो भवति। तर्हि तु स्तूय इति रूपं जायते। उकारस्य ह्रस्वः इति ह्रस्वः तु स्तूय इति रूपं जायते। उकारस्य गुणो यङ् लुकोः इति सूत्रेण गुणो भवति। अभ्यासे उकारस्य गुणो भवति। गुणे कृते तो स्तूय इति रूपं जायते। तो इत्यत्र अभ्यासे
ओकारात् इणः परस्य आदेशस्य धातोः सकारस्य आदेश प्रत्यययोः इति सूत्रेण मूर्धन्यादेशे षकारे आदेशे कृते तस्मात् परस्य तकारस्य ष्टुत्वेन टकारे तोष्टूय इति रूपं जायते। तोष्टूय इति यङन्तो धातुः अस्ति, तस्मात् धातोः लट् लकारः अस्ति। तोष्टूय धातोः लट् लकारः कर्मणि अर्थे, कर्मणि अर्थे लट् लकारः अस्ति, न तु कर्तरि। कर्मणि अर्थे लकाराः कर्मणि अपि भवन्ति, कर्तरि अपि भवन्ति, भावे अपि भवन्ति, पठिष्यन्ति। लः कर्मणि च भावे च कर्मकेभ्यः। लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः, अकर्मकेभ्यो भावे कर्तरि च। सकर्मकत्वात् अस्मात् यङन्तात् तोष्टूय इति धातोः अत्र कर्मणि अर्थे लकारो वर्तते, लट् लकारः, तस्य स्थाने शानजादेशः अस्ति। अतः शत्रिशान च अवप्रथमा समानाधिकरणे, यद्यपि अप्रथमा समानाधिकरणे विहितः क्षत्रिय आदेशः सानच आदेशश्च, तथापि समानाधिकरण्येपि भवति क्वचित् क्वचित्। अत्र समानाधिकरण्यम् अस्ति प्रथमान्तेन, तोष्टूयमानः कः? विभुः। विभुः इति प्रथमान्तं, तथापि शानजादेशः जातः, लटः स्थाने शानची अनुबन्धलोपे आन इति अवशिष्यते। तोष्टूय आन सार्वधातुके यक् इति सूत्रेण आने परे सार्वधातुकम् अस्ति, सार्वधातुकं वर्तते शानच् तिंशित् सार्वधातुकं षित्वात् शानचि शकारस्य संज्ञा वर्तते, अतः शानच् षित् अस्ति, षित्वात् तस्य सार्वधातुक संज्ञा अस्ति। तस्मिन् सार्वधातुके परे धातोः यक् प्रत्ययो विहितः, सार्वधातुके यक् इति सूत्रेण यकि प्रत्यये कृते किं रूपं जातं? तोष्टूय तोष्टूय इति धातुः वर्तते, तस्मात् परः यक् प्रत्ययः वर्तते। तोष्टूय य आन, आने मुक् इति सूत्रेण मुगागमो विहितः। आने परे मुगागमो भवति, तर्हि मुगागमे कृते किं रूपं जातं? तोष्टूय य मान, धातोः अकारस्य अतो लोपः इति लोपे वर्णसम्मेलने तोष्टूयमानः इति कृदन्तं प्रातिपदिकं सिद्ध्यति। तस्मात् प्रथमैकवचने सौ पुल्लिङ्गे तोष्टूयमानः इति पदं सिद्ध्यति। इदं पदं विभुः इत्यस्य पदस्य विशेषणं, सम्पूर्णं वाक्यमेव विशेषणं। विभुः इत्यस्मात् पूर्वं यद् यद् वर्तते पदं, तेषां सर्वेषां पदानां यः समवायः वाक्यं, तद् वाक्यं विशेषणम् अस्ति विभुः इत्यस्य। विभुः परमात्मा कीदृशः अस्ति? यः श्रौत्रार्हन्ति जनैः पुण्यैः महर्षिभिः अहर्दिवं तोष्टूयमानः अस्ति। तोष्टूयमानः इत्यग्रे अपि पदं वर्तते। अनेन अपिना किं क्रियते? अनेन अपिना अगुणस्य तुष्टूयमानोऽप्यगुणो, विभोः विशेषणं वर्तते अगुणः। अगुणस्य परमात्मनः स्तुतिः अर्थात् गुणवर्णनं कथं? परमात्मा तु अगुणः वर्तते। यदि अगुणः वर्तते तर्हि तस्य
स्तुतिः कथं भवितुम् अर्हति, कथं महर्षिभिः सह तो स्तूयते। आपाततः विरोधः प्रतिभाति, गुणस्य स्थितिर्भवितुं नार्हति। स्तुतिर्नाम गुणवत्वेन अभिधानम्। यस्य गुणाः सन्ति तस्यैव गुणवत्वेन अभिधानं कर्तुं शक्यते। गुणवतः एव स्तुतिर्भवति, अगुणस्य तु स्तुतिर् कथं भवितुम् अर्हति इति विरोधः प्रतीयते। परन्तु अयं विरोधः आपाततः प्रतीयमानः अस्ति, वस्तुतः विरोधो नास्ति। कुतः? यतोहि परमात्मा अगुणः वर्तते परमार्थतः, किन्तु व्यावहारिकं तस्य जगत्कर्तृत्वादिकं जगत्कर्तृत्वादिकाः अनन्ताः अचिन्त्याः गुणाः सन्ति। यथा वियदादिकं तथैव परमात्मनः व्यावहारिकाः गुणाः अनन्ताः एव सन्ति। यान् गुणान् गायन्ति निरन्तरं ऋषयः। श्रुतिः अपि गायति, स्मृतयोऽपि गायन्ति। श्रुतिः निगदति यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिशं विशन्ति तत् विजिज्ञासस्व तत् ब्रह्म। श्रुतिः वर्तते। परमात्मनः एव सर्वाणि भूतानि जायन्ते, परमात्मनैव सर्वं जगत् सदा पाल्यते, परमात्मनि एव सर्वं जगत् अन्ते लीयते। ब्रह्मसूत्रस्य सूत्रं वर्तते, जन्माद्यस्य यतः अस्य दृश्यमानस्य स्थावरजङ्गमात्मकस्य समस्तस्य प्रपञ्चस्य यतः यस्मात् परमात्मनः जन्मादि आदिपदेन स्थितिः लयश्च गृहीतव्यः। जन्म स्थितिः लयश्च यस्मात् परमात्मनः, यस्मिन् परमात्मनि येन परमात्मना भवति सो परमात्मा वर्तते। स्मृतयोऽपि गायन्ति, जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्मविदाय आदि कवये मुह्यन्ति यत् सूरयः तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। पद्मपुराणेऽपि सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। एवं रूपेण श्रुतिभिः स्मृतिभिः तथैव महर्षिभिश्च परमात्मा निरन्तरं गीयते, स्तूयते, पुनः पुनः प्रतिदिनं स्तूयते। यद्यपि स परमात्मा परमार्थतः अगुणः वर्तते, आपाततः प्रतीयमानं विरोधं दर्शयितुम् अपि शक्यः। तो स्तूयमानः अपि वस्तुतः अगुणः निर्गुणः यः विभुः परमात्मा स विजयते तरां सर्वोत्कर्षेण वर्तते। तदेव एकं सत्यम् अन्यत् सर्वं मिथ्या वर्तते। ब्रह्म सत्यं जगन्मिथ्या। जगतः
व्यावहारिकं सत्यत्वं पारमार्थिकं सत्यत्वं तु एकस्य परमात्मनः एव नास्ति। स एव आदौ अपि आसीत्, स एव इदानीम् अपि अस्ति, स एव अग्रेपि भविष्यति, प्रलयकालेपि भविष्यति। सः सत् सत्पदवाच्यः परमात्मा, सच्चिदानन्दघनः परमात्मा वर्तते। स एव सत्, स एव चित्, स एव आनन्दः वर्तते। सः परमात्मा सर्वोत्कर्षेण विजायते तराम्। अस्य पदस्य व्याख्या अवशिष्टा वर्तते। विजायते तराम् इति पदं कथं सिद्ध्यति? अस्य व्याख्या अग्रिमे दिने अस्माभिः करिष्यते। अद्य एतावदेव अस्तु। ओम शान्तिः शान्तिः शान्तिः।